శ్రీమాత్రే నమః. దేవీ నారాయణ్యం దశకం 26. రాజా పురాసీత్ సురథాభిధానః స్వారోచిషే చైత్రకులావతంసః మన్వంతరే సత్యరతోవధాన్యః సమ్యక్ ప్రజాపాలనమాత్రనిష్టః వీరోऽపి దైవాత్ సమరే సకోలా విధ్వంసిభిః శత్రుబలైర్జితः సన్ त्यक्त्वा स्वराज्यं वनमेत्य शान्तं सुमेधसं प्राप मुनिं शरण्यं तपोवनं निर्भयमावसन्दृच्छायाश्रितः शीतलवातपृक्तः स एकदा राज्यगृहादिचिन्तापर्याकुलः कञ्चिदपश्यदार्तं राजा तमूचे सुरथोऽस्मि नाम्ना जितोरिभिर्भ्रष्टविभूतिजालः गृहादिचिन्तामदितान्तरङ्गः कुतोऽसि कस्त्वं वद मां समस्तम् श्रुत्वेति स प्रत्यवदत्समाधिनामास्मि वैश्यो हृतसर्ववित्तः पत्नीसुताद्यः स्वगृहन्निरस्तः अपि सोत्कण्ठमिमां स्मरामि अनेन साकं सुरथो विनीतः मुनिं प्रणम्याह समाधिनामा गृहन्निरस्तोऽपि गृहादिचिन्तां करोति सोत्कण्ठमयं महर्षे ब्रह्मैव सत्यं परमद्वितीयं मिथ्या जगत्सर्वमिदं च जाने तथापि मां बाधत एव राज्यगृहादिचिन्ता वद तस्य हेतुम् ऊचे तपस्वी शृणु भूपमाया सर्वस्य हेतुः स गुणा सा बन्धं च मोक्षं च करोति सैव सर्वेऽपि माया वसगा भवन्ति ज्ञानं हरेरस्ति विदेश्च किन्तु क्वचित् कदाचिन्मिलितौ मिधस्तौ विमोहितौ कस्त्वमरेणुकस्त्वम् एवं विवादं किल चक्रतु स्म ज्ञानं द्विदैकं तपरोक्षमन्यत् परोक्षमप्येतदवेहि राजन् आद्या महेशः कृपया विरक्त्या भक्त्या महत्सङ्गमतश्च लभ्यं न्याये तदाप्नोति स सर्वमुक्तो द्वेषश्च रागश्च न तस्य भूपा ज्ञानं द्वितीयं खलु शास्त्रवाक्यविचारतो बुद्धिमतैव लभ्यम् क्षमादिहीनो न च शास्त्रवाक्यविचारमात्रेण विमुक्तिमेति देव्यः कटाक्षैर्लभते च भुक्तिं मुक्तिं च सा केवलभक्तिगम्या सम्पूज्यता